पूर्णबोध गुरुतीर्थपयोधि पारा कामारिमाक्षविषमाक्षिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालि सेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्ति जगत्सु सत्त्वनीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्य प्रजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमु विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदाता स्वपादकम् जध्वज भक्तिमद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽभतु माम् सदाजम् श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्त सम्पत् देवस्वभावो दिविजद्रुमोजमिष्टप्रदोमे सततम् स भूजात् भव्यस्वरूपो भव दुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेषु दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदारभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान्हत्वा सनो व्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयसुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगदाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितोऽग्रहमहापापहस्तत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायित यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्र